संस्कृत भारती कार्यकर्ता प्रथम हिंदी भाषणमासीत् अनन्तरं इंग्लिश भाषणमासीत् इदानीं संस्कृतेन किञ्चित् तदर्थम् आरंभे एकां घटनां वदामि। ये संस्कृतं न जानन्ति तेषां सम्बन्धे। एतत् 10 वर्ष पुरातन घटना। आन्ध्रप्रदेशे राजमंड्री तत्र एषा घटना। शिक्षक प्रशिक्षण शिबिर निमित्तम् अहं राजमंड्री गतवान्। एक प्रेस कॉन्फरेंस आसीत्। 10-12 पत्रिका प्रतिनिधि जनाः उपस्थिताः। अहम् आरंभे उक्तवान्, इंग्लिश मध्ये उक्तवान्, I will speak in Sanskrit for 2 minutes and afterwards I will talk in English. तदा out of 10-12 5-6 पत्रकाराः उक्तवन्तः, no we don't know Sanskrit, please talk in English. अहं पुनः उक्तवान्, please give me 2 minutes. एक पत्रकारः बहु कुपितः क्रुद्धः। सः उक्तवान्, मिस्टर शास्त्री, I don't know Sanskrit, whatever you want to tell in English. I didn't care. अहम् एवम् उक्तवान्, अहं संस्कृते आरम्भं कृतवान्। अस्माकं देशः भारतदेशः, भारतस्य प्राचीनभाषा संस्कृतभाषा। केवलं प्राचीनभाषा न, आधुनिकभाषा अपि संस्कृतभाषा। अहं वर्तमानकालभाषा संस्कृतभाषा। अहं संस्कृते सम्भाषणं करोमि, जनाः अर्थं जानन्ति। अहं कश्मीरतः कन्याकुमारी पर्यन्तं यात्रा समये रेल स्थानके बस स्थानके संस्कृत सम्भाषण समये अशिक्षित कूली जनाः अपि मम संस्कृतं श्रुत्वा अर्थं जानाति, कष्टं न भवति। कारणं सर्वभारतीयभाषासु अधिकाः शब्दाः संस्कृत शब्दाः। Then I stopped. Then that fellow was angry. He said, this Sanskrit I can understand. If you can understand this Sanskrit, then which is that Sanskrit which you don't understand? That Sanskrit which you have heard in the form of mantras, that Sanskrit which you have heard in the form of shlokas, that Sanskrit which you have heard during while Shastra discussion, debate, that Sanskrit which you have studied in schools and colleges through rote learning and memorizing Rama, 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 etc., etc., that made it difficult. भाषा कठिना सरला इति। सर्वभाषासु सरल भाषा अस्ति, प्रौढ भाषा अस्ति। संभाषण भाषा सरला, साहित्य भाषा प्रौढा। इंग्लिश मध्ये अपि संभाषण इंग्लिश सरल, शेक्स्पियर इंग्लिश प्रौढम्। सरलम् इति पाठनपद्धति कारणतः भवति, संस्कृते अपि एवं सरलसंस्कृतम् अस्ति इति। चिन्तां न करोतु। संस्कृते यदि अवधानपूर्वकं शृणोति अर्थं जानाति। अस्तु, इदानीं संस्कृतभाषा किं कदापि व्यवहारभाषा आसीत् वा? आम्, संस्कृतभाषा व्यवहारभाषा आसीत्, जनभाषा आसीत्, लोकभाषा आसीत्, सामान्य जनभाषा आसीत्, संभाषणभाषा। प्रमाणं किं? प्रूफ किम्? एकमेव प्रमाणं पर्याप्तं। व्याकरण महाभाष्यं। पतंजलि रोड व्याकरण महाभाष्य 84 वॉल्यूम्स सन्ति। आरंभतः अंतपर्यन्तं पतंजलि उदाहरण वाक्यं लोक व्यवहार वाक्यं ददाति। हंड्रेड्स थाउजेंड्स लैक्स ऑफ सेंटेंसेस सामान्य जन व्यवहार वाक्यानि पतंजलि काव्य वेद श्लोक कालिदास कोट न करोति। सामान्य लोक व्यवहार संभाषण वाक्यानि स्वीकरोति। तर्हि प्राचीन काले संस्कृत भाषा लोकभाषा आसीत्, जनभाषा आसीत्।
इदानीं ग्रन्थभाषा अस्ति आसीत् तत् इदानीं पुनः जनभाषा अद्य पुनः लक्षशः जनाः वदन्ति परन्तु तुलनां करो भारतं कदापि एकभाषाभाषी देशः न आसीत् केवलं संस्कृतं न आसीत् भारतं बहुभाषी देशः आसीत् संस्कृत कोएक्सिस्टेड विद ऑल अन्य भाषाः तदेव तस्य वैशिष्ट्यम् आरम्भं करोतु अद्य इदानीम् एकः शब्दः इंग्लिश शब्दं वदामि प्रकृतं सः शब्दः राजनीतिजनानां बहु आकर्षकः शब्दः इन्क्लूसिव इति शब्दः भारतम् इन्क्लूसिव समावेशकं सर्व समावेशकं भारतम् इन्क्लूसिव किमर्थम् अस्ति भारतीय संस्कृतिः इन्क्लूसिव किमर्थम् अस्ति एतत् इन्क्लूसिव्नेस् समावेशकता तदेव संस्कृतस्य प्रधानं भारतम् अद्य यदि इन्क्लूसिव अस्ति आल् इन्क्लूसिव अस्ति अत्र कारणं संस्कृतम् एकं सन्निहितः भवता वदन्ति आनो भद्रा कृतो यन्तु विश्वतः सर्वदेव नमस्कारः केशवं प्रति गच्छति सर्वमपि एतादृश समावेशकचिन्तनं संस्कृतस्य तर्हि इदानीं किमर्थम् एतादृश समाजे भेदभावना आगता उच्च नीच भेदभावना जाति भेदभावना स्पृश्य अस्पृश्य भेदभावना प्रांत भेदभावना भाषा भेदभावना उत्तर दक्षिण भेदभावना सर्वविध भेदभावनानां मूलं किमर्थं मूलं किं यदा भारतदेशे संस्कृतभाषा लोकभाषा आसीत् जनभाषा आसीत् तदा भेदभावना न आसीत् जातिः आसीत् परन्तु जाति भेदः न आसीत् उत्तर दक्षिण आसीत् परन्तु उत्तर दक्षिण भेदः न आसीत् लघु लघु राज्यानि आसन् परन्तु राज्य भेदभावना न आसीत् राजराज मध्ये युद्धम् अभवत् परन्तु भेदभावना न अभवत् स्पृश्यास्पृश्य भेदभावना न आसीत् तर्हि एषा भेदभावना कदा उत्पन्ना संस्कृतभाषायाः ह्रासः अभवत् समाजे विकृतिनिर्माणम् अभवत् पुनः संस्कृतभाषां जनभाषां करोतु विकृतिनिवारणं भवति पुनः सर्वत्र पवित्रता निर्माणं भवति गंगा यथा पावित्र्य निर्माणं करोति संस्कृत गंगा गंगा द्वयमेव जाह्नवी गंगा संस्कृत गंगा जाह्नवी गंगा जाह्नवी यथा अस्ति तथा संस्कृत पुनः संस्कृत गंगा सर्वत्र प्रवाहः भवतु सर्वत्र पवित्रता निर्माणं भवति यदा संस्कृत भाषा लोकभाषा आसीत् तदा भारतदेशः जगद्गुरुः आसीत् ज्ञान विज्ञान क्षेत्रे भारतदेशः शिखर क्षेत्रे आसीत् ह्रासः अभवत् ज्ञान क्षेत्रे अपि अद्य अन्यान्य क्षेत्रे अपि भारतं पृष्ठतः यदि भारतं पुनः जगद्गुरु स्थाने स्थापनीया संस्कृत भाषा पुनः अग्रे आनेतव्या संस्कृत भारत्याः कार्यमपि सर्वेषाम् अस्माकं कार्यम् अपि एतदेव एवं बहूनि उदाहरणानि वक्तुं शक्यते अद्यतन बहूनां समस्यानां कारणम् उत्तरं कारणम् इत्युक्ते संस्कृतस्य ह्रासः उत्तरं संस्कृतस्य उन्नतिः चिन्तयन्तु जनाः वेदान्तम् इच्छन्ति किं वेदान्तस्य भाषा न आवश्यकी भगवद्गीता आवश्यकी भगवद्गीतायाः भाषा न आवश्यकी वेदः आवश्यकः वेदस्य भाषा न आवश्यकी आयुर्वेदः आवश्यकः आयुर्वेदस्य भाषा न आवश्यकी योगः आवश्यकः योगस्य भाषा न आवश्यकी योगं पाठयति योगस्य किमर्थम् आयुर्वेद विकासः न भवति किमर्थं वेदान्तस्य जीवने आचरणं न भवति
किमर्थमित्युक्ते वेदान्तस्य भाषा परित्यक्ता, भगवद्गीतायाः भाषा परित्यक्ता, योगस्य भाषा परित्यक्ता, आयुर्वेदस्य भाषा परित्यक्ता। अतः एव वयं पूर्णं न प्राप्तवन्तः। तर्हि तस्याः भाषायाः विकासः करणीयः। अन्ते एकम् उदाहरणम्, एकमेव विषयम् उक्त्वा अहं समाप्तं करोमि। अद्य ज्ञानयुग इति वदन्ति। सर्वत्र नॉलेज टेक्नोलॉजी, नॉलेज सोसाइटी, नॉलेज इकोनॉमी, नॉलेज इंडस्ट्री शब्दाः प्रचलिताः। यस्य देशस्य समीपे नॉलेज अस्ति, ज्ञानमस्ति, सः देशः विश्वे नॉलेज सुपर पवर् भवति। भारतं पुनः विश्वगुरुं कर्तुं, नेतारं कर्तुं, विश्व अग्रणीं कर्तुं, ज्ञानयुगे भारतम् अग्रे आनेतुं संस्कृतवाङ्मये विद्यमानं ज्ञानभण्डारम् एकं बहुश्रेष्ठम् उपकरणम्। संस्कृतभारत्याः सम्भाषणशिबिरद्वारा, संस्कृतभाषाद्वारा भारतस्य पुनः जगद्गुरुस्थाने स्थापनमेव अस्माकं कार्यं। संभाषणद्वारा संस्कृतभाषायाः पुनरुज्जीवनं, संस्कृतभाषायाः द्वारा भारतीयज्ञानस्य पुनरुज्जीवनं, समाजस्य सङ्घटनं, समाजस्य परिवर्तनं, व्यक्तिपरिवर्तनं, संस्कृतेन व्यक्तिपरिवर्तनं, व्यक्तिपरिवर्तनेन समाजपरिवर्तनं, समाजपरिवर्तनेन राष्ट्रपरिवर्तनं, राष्ट्रपरिवर्तनेन विश्वपरिवर्तनं। संस्कृतं कियत् प्राक्टिकल् इति एकं शब्दं, व्यावहारिकम् इत्यस्य एकं लघु उदाहरणं वदामि। वैश्विकस्तरे अपि संस्कृतस्य आवश्यकता व्यक्तिगतस्तरे, सामाजिकस्तरे, राष्ट्रीयस्तरे, वैश्विकस्तरे अपि। इदानीं वैश्विकस्तरे यत् सिविलैसेशनल् क्लैशस् प्रचलन्ति, तत्र तु आल् इन्क्लूसिव् संस्कृतचिन्तनम् एव विश्वं योजयितुं शक्नोति। परन्तु व्यावहारिकरूपेण अहं वदामि, इदानीं विश्वे सर्वत्र योगप्रचारः, आयुर्वेदप्रचारः, वेदान्तप्रचारः, भगवद्गीताप्रचारः, आर्ट् आफ् लिविङ्ग् प्रचारः, अमृतानन्दमयी विचारप्रचारः, एवं भगवद्गीता प्रचारः, एवं प्रकारेण भारतीयविद्याः विश्वे सर्वत्र प्रसरन्ति। आर्ट ऑफ लिविंग कार्यं श्री श्री रविशंकर गुरुजी कार्यं 150 देशेषु उदाहरणम् एवं एकैकस्य कार्यं विश्वे सर्वत्र प्रसरति। एतेषां सर्वेषां कृते कॉमन् किम् इति पश्यतु। गीता, आयुर्वेद, वेदांत, लक्ष जनाः ये विश्वे सर्वत्र वेदांत, आयुर्वेद, ध्यान, आर्ट ऑफ लिविंग इत्यादि पठन्ति, तेषां सर्वेषां कृते कॉमन् रूपेण, सामान्य रूपेण, आधार रूपेण संस्कृतम् अस्ति। अतः संस्कृतमेव एतेषां सर्वेषां विश्वे समायोजनं कर्तुं शक्नोति। एतेन संस्कृत आधारेण पुनः विश्व भ्रातृत्व निर्माणं, विश्व कल्याणं साध्यम्। एतादृश महत् कार्यं संस्कृत भारती कार्यकर्तृभिः अस्माभिः सर्वैः एतत् महत् कार्यं करणीयम् इति निवेद्य मम वचनानि